ॐ श्री गणेशाय नमः। ॐ नमः शिवाय। अथ श्री शिवमहिम्न स्तोत्रम्। ॐ महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णान् ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः। पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत्त जगदुदयरक्षा प्रलयकृत्। त्रयीवस्तुं व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीं। विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वय्यनवसरदुस्तो हतधियः। कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषाम्। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः। कपालं चेति यत्तव वरदतन्त्रोपकरणम्। सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहिताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति। परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव। स्तुवञ्जिह्येमि त्वां न खलु ननु धृष्टा मुखरता। त्वमात्मानं यत्रात्यदुपरि विरिञ्चिर्हरिरधः।
परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमु न वृत्तिर्न फलति अयत्रादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे वाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविसंसंहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः सपश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौष्ठं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः प्रशतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः सर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीड्यन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलवलिमाधाय पदयोः यदेकोनेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगतां नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः
नमः सर्वस्मै ते तदिदमतिसर्वाय च नमः। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम्। अथ श्री शिवमहिम्नस्तोत्रम्। ॐ महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णान्। ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः। अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः। पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत्त जगदुदयरक्षा प्रलयकृत्। त्रयीवस्तुं व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीं। विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वय्यनवसरदुस्थो हतधियः। कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे। त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषाम्। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः। कपालं चेति यत्तव वरदतन्त्रोपकरणम्। सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहिताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति। परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव।
स्तुवञ्जिह्येमि त्वां न खलु ननु धृष्टा मुखरता त्वमात्मानं यत्रात्यदुपरि विरिञ्चेर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमुनवृत्तिर्न फलति अयत्रादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन्वरिवसितरित्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविसंसंहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः प्रशतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः सर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीड्यन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलवलिमाधाय पदयोः यदेकोनेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः
नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः। नमः सर्वस्मै ते तदिदमतिसर्वाय च नमः। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम्। अथ श्री शिवमहिम्नस्तोत्रम्। ॐ महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णान्। ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः। अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः। पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। तवैश्वर्यं यत्त जगदुदयरक्षा प्रलयकृत्। त्रयीवस्तुं व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीं। विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वय्यनवसरदुस्तो हतधियः। कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे। त्रयीसाङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषाम्। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः। कपालं चेति यत्तव वरदतन्त्रोपकरणम्। सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहिताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् ब्रूते सकलमपरस्त्वं ध्रुवमिति। परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये।
समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्येमि त्वां न खलु ननु धृष्टा मुखरता त्वमात्मानं यत्रात्यदुपरि विरिञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमु न वृत्तिर्न फलति अयत्रादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन्वरिवसितरित्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविसंसंहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः प्रशतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः सर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीड्यन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलवलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम्
नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः। नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः। नमः सर्वस्मै ते तदिदमतिसर्वाय च नमः। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम्। अथ श्री शिवमहिम्नस्तोत्रम्। ॐ महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णान्। ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः। अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः। पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। तवैश्वर्यं यत्त जगदुदयरक्षा प्रलयकृत्। त्रयीवस्तुं व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीं। विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वय्यनवसरदुस्तो हतधियः। कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषाम्। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः। कपालं चेति यत्तव वरदतन्त्रोपकरणम्। सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहिताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति।
परोध्रोव्याध्रोव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्येमि त्वां न खलु ननु धृष्टा मुखरता त्वमात्मानं यत्रात्यदुपरि विरिञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमु न वृत्तिर्न फलति अयत्रादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे वाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविसंसंहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः सपश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः प्रशतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः सर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीड्यन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलवलिमाधाय पदयोः यदेकोनेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा
त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां। नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः। नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः। नमः सर्वस्मै ते तदिदमतिसर्वाय च नमः। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम्। ॐ श्री शाम्ब सदाशिवाय नमः इति श्री महिम्न स्तोत्रम्। ॐ